उपासते तेषां समूढता मृत्यु संसारसागरात् भवामि चिराद्वार्थो मोहियावसितो चेतसाम् मोय्येव मनो आदर्शयो मोयि बुद्धिर्निवेशय निवसिष्यसि मय्येव अतो ऊर्ध्वं संशयो अतो चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयज्ञेन ततो मामिच्छाप्तुं धनञ्जय अभ्यासेऽपि असमर्थोऽसि मत्कर्म परं भव मदर्थमपि कर्माणि कुर्वन् सिद्धिम् अवाप्स्यसि अर्थेऽपि अशक्तोऽसि कर्तुं मद्यमाश्रितः सर्वकर्म फलत्यागं ततो कुरु यदात्मवान् श्रेयोज्ञानम् अभ्यासात् येन ध्यानं विशिष्यते ध्यानात् कर्म फलत्यागः त्यागात् शान्ति अनन्तरम् अदेशः सर्वभूतानां मैत्रो करुण एव च निर्मम निरहंकारः समो दुःख सुख शमी सन्तुष्टो सततं योगी यदात्मनिर्निश्चयो मय्यर्पितो मनोबुद्धि यो मद्भक्तः स मे प्रियः यस्मात् न उद्विजते लोको लोकात् न उद्विजते च यः हर्षमर्ष भयो उद्वेगै मुक्तो यः अनपेक्ष शुचिदक्ष उदासीन पदव्ययः सर्व आरम्भ परित्यागी यो मद्भक्तः स मे प्रियः यो न हृष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभ अशुभ परित्यागी भक्तिमान् यो स मे प्रियः समशत्रौ च मित्रे च तथा मान अपमानः शीतोष्ण सुख दुःखेषु समसंग विवर्जितः तुल्यो निन्दा स्तुतिमौनि सन्तुष्ट येन केनचित् अनिकेतो स्थितिमौनि भक्तिमान् मे प्रियो नरः यदु धर्म अमृतमिदं यथा उक्तं पर्युपासते श्रद्धोधा